सिद्धकुञ्जिकास्तोत्रम्। ॐ शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं, येन मन्त्रप्रभावेण चण्डिजापशुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं, न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्, अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती, मारणं मोहनं वंशं स्तम्भनोच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः।